सहस्रारस्तुतिः सहस्रार महाशूर रणधीर गिरास्तुतिम् षट्कोण रिपुहृद्बाण संत्राण करवाणिते यस्त्वत्तस्तप्त सुतनुः सोत्ति मुक्ति फलम् किल नातप्त तनुरित्यस्तौत् ख्याता वाक् त्वाम् महौजस हतवक्रद्विषच्चक्र हरिचक्र नमोऽस्तु ते प्रकृतिघ्न सताम् विघ्न त्वमभग्न पराक्रम कराग्रे भ्रमणम् विष्णोः यदा ते चक्र जायते तदा द्विधापि भ्रमणम् दृश्यतेऽन्तर्बहिर्द्विषाम् वरादवध्य दैत्यौघ शिरः खण्डन चातुरी हरेरायुध ते दृष्टा न दृष्टा या हरायुधे अवार्य वीर्यस्य हरेः कार्येषु त्वम् धुरन्धरः असाध्य साधको राट्ते त्वम् चासाध्यस्य साधकः ये विघ्नकन्धराश्चक्र दैतेयास्तव धारया त एव चित्रमनयंस्तथाप्यच्छिन्नकन्धराम् अरे तवाग्रे नृहरेररिः कोऽपि न जीवति नेमे तवाग्रे कामाद्या नेमे जीवन्त्वहो द्विषः पवित्रपविवत्त्राहि पवित्रीकुरु चाश्रितान् चरणश्रीश चरणौ स्थिरीकुरु मनःसुनः यस्त्वम् दुर्वाससः पृष्ठ निष्ठो दृष्टोऽखिलैः सुरैः अस्तावय स्वभर्तारम् सत्त्वम् स्तावय मद्गिरा भूस्थदुर्दर्शनम् सर्वम् धिक्कुरुष्व सुदर्शन वायोः सुदर्शनम् सर्वस्यायोध्यम् कुरुते नमः सुष्ठु दर्शय लक्ष्मीश तत्त्वम् सूर्यायुतप्रभ द्वारन्नः कुरु हर्याप्त्यै कृतद्वार त्वमस्यपि पद्यानि निरवद्यानि वादिराजाभिदः सुधीः द्वादश द्वादशारस्य चक्रस्य स्तुतये कृता